उत्तमम्। शारदा वदतु, आनन्दार्थं किं करोति? अहम् आनन्दार्थं पश्यामि। आनन्दार्थं पठति, आनन्दार्थं क्रीडति, आनन्दार्थं क्रीडति। अहं पठनार्थं ग्रन्थालयं गच्छामि, पठनार्थं ग्रन्थालयं गच्छामि। पठनार्थं कुत्र कुत्र गच्छति? अहं पठनार्थं न, प्रमोदः वदतु। पठनार्थं शालां गच्छामि। पठनार्थं ग्रन्थालयं गच्छति। उत्तमम्। पठनार्थं विद्यालयं गच्छामि। औषधार्थं औषधालयं गच्छति। रमेशः पठनार्थं विद्यालयं गच्छति। पठनार्थं किमर्थं विद्यालयं गच्छति? सर्वे वदन्तु। रमेशः पठनार्थं विद्यालयं गच्छति। किमर्थं विद्यालयं गच्छति? पठनार्थं विद्यालयं गच्छति। पुनः वदन्तु। रमेशः पठनार्थं विद्यालयं गच्छति। उत्तमम्। रमेशः पठनार्थं विद्यालयं गच्छति। अहम् उत्तरं वदामि, भवन्तः प्रश्नं वदन्तु। राधाकृष्णः विद्यालयं गच्छति। राधाकृष्णः पठनार्थं विद्यालयं गच्छति। राधाकृष्णः किमर्थं विद्यालयं गच्छति? राधाकृष्णः किमर्थं विद्यालयं गच्छति? पुनः वदन्तु। राधाकृष्णः किमर्थं विद्यालयं गच्छति? सीता पठनार्थं ग्रन्थालयं गच्छति। सीता किमर्थं ग्रन्थालयं गच्छति? रामः ध्यानार्थं मन्दिरं गच्छति। रामः किमर्थं मन्दिरं गच्छति? आनन्दार्थं दूरदर्शनं पश्यति। आनन्दार्थं किमर्थं पश्यति? आनन्दार्थं किमर्थं गच्छति वा? न न, किमर्थं दूरदर्शनं पश्यति? किमर्थं दूरदर्शनं पश्यति? वदन्तु। किमर्थं दूरदर्शनं पश्यति? आनन्दार्थं दूरदर्शनं पश्यति। किमर्थं दूरदर्शनं पश्यति? औषधार्थं चिकित्सालयं गच्छति। किमर्थं चिकित्सालयः गच्छति? फलार्थम् उद्यानं गच्छति। किमर्थम् उद्यानं गच्छति? भोजनार्थम् उपाहारमन्दिरं गच्छति। किमर्थम् उपाहारमन्दिरं गच्छति? पठनार्थं सखीगृहं गच्छति। किमर्थं सखीगृहं गच्छति? आनंद के लिए, शांति के लिए, संतोष के लिए इन सबों का प्रश्न किमर्थम शब्द से कर सकते हैं। यतीन्द्रः उत्तिष्ठतु। यतीन्द्रः उत्तिष्ठति। यतीन्द्रः किं करोति? यतीन्द्रः उत्तिष्ठति। आदित्यः उत्तिष्ठतु। यतीन्द्रः उत्तिष्ठति, आदित्यः अपि उत्तिष्ठति। यतीन्द्रः उत्तिष्ठति, आदित्यः अपि उत्तिष्ठति। आदित्यः उपविशतु। आदित्यः उपविशति। यतीन्द्रः अपि उपविशति। आदित्यः उपविशति, यतीन्द्रः अपि उपविशति। श्रीनिके लिखतु। शारदा अपि लिखतु। श्रीनिका लिखति, शारदा अपि लिखति। श्रीनिका लिखति, शारदा अपि लिखति। नाटकं पश्यति, चित्रम् अपि पश्यति। नाटकं पश्यति, चित्रम् अपि पश्यति। अहं वाक्यद्वयं वदामि। रामः गच्छति, कृष्णः गच्छति। भवन्तः वदन्तु। रामः गच्छति, कृष्णः अपि गच्छति। वदन्ति वा? रामः गच्छति, कृष्णः गच्छति। रामः गच्छति, कृष्णः अपि गच्छति। रमेशः उपविशति, कृष्णः उपविशति। रमेशः उपविशति, कृष्णः अपि उपविशति।
मैं हिंदी जानती हूँ, संस्कृत भी जानती हूँ। यहाँ भी शब्द के स्थान पर अपि शब्द का प्रयोग किया गया है। यतीन्द्र उत्तिष्ठतु, आगच्छतु। अस्तु आगच्छामि। जलं पिबतु। अस्तु पिबामि। गच्छतु। अस्तु गच्छामि। भवान् गायति वा? अस्तु गायतु। पठति संस्कृतं। मास्तु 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 मास्तु, अहं ताडयामि। अस्तु ताडयतु। वदतु। अस्तु अस्तु अस्तु। अस्तु। देवः प्रत्यक्षः भवति। सः भवान् पृच्छति अथवा भवती पृच्छति, विद्यां ददातु, धनं ददातु। देवः किं वदति? तथास्तु। किं वदति? तथास्तु। अस्तु शब्द का प्रयोग हम स्वीकारात्मक अर्थ में करते हैं, जैसे अस्तु आगच्छामि। अस्तु पिबामि। वयम् इदानीम् एकं सुभाषितं शृणुमः। षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छता, निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता। षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छता, निद्रा तन्द्रा भयं क्रोधः आलस्यं दीर्घसूत्रता। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवमस्ति। यः पुरुषः ऐश्वर्यमिच्छति, समृद्धिम् इच्छति, अभिवृद्धिम् इच्छति, सम्पदमिच्छति, सः एतान् सर्वान् दोषान् दूरीकुर्यात्। के ते दोषाः? निद्रा। सर्वत्र निद्रा न करणीया। तन्द्रा, सर्वदा निद्रावस्थायामेव भवति, तथा न भवेत्। तन्द्रा न भवेत्। भयं, सर्वेषु विषयेषु भयं न भवेत्। क्रोधः, कोपः, यत्र यत्र आवश्यकता अस्ति तत्र कोपः करणीयः। यत्र कोपस्य आवश्यकता नास्ति तत्र क्रोधः न दर्शनीयः। आलस्यं, वयं तु सर्वदा विद्यार्थिनः एव। जीवने सर्वस्मिन् क्षणे अपि वयं शिक्षणं प्राप्नुमः। अतः अस्मासु कदापि आलस्यं न भवेत्। दीर्घसूत्रता, कार्यम् अद्य करोमि, न श्वः करोमि, परश्वः करोमि, परश्वः सायंकाले करोमि, एवं विलम्बः न भवेत्। अद्यतनकार्यम् अद्य करोमि, इदानीमेव करोमि इति एवं भवेत्। तात्पर्य, कल्याण चाहने वाले पुरुषों के द्वारा निद्रा, तंद्रा, क्रोध, भय, आलस्य और दीर्घ सूत्रता, इन 6 दोषों का त्याग कर देना चाहिए। अहम् इदानीम् एकं लघु कथां वदामि। कश्चन आश्रमः, तत्र धौम्यः इति महर्षिः पाठयति स्म। बहु शिष्याः तस्य समीपे पठनार्थम् आगच्छन्ति स्म। एकदा महती वृष्टिः आसीत्। क्षेत्रं सर्वम् अपि जलपूर्णम् आसीत्, जलप्रवाहः आसीत्। धौम्यः शिष्यम् आह्वयति,
वदति अपि। शिष्य, कृषिक्षेत्रं सर्वं जलपूर्णमस्ति, सर्वत्र प्रवाहः अस्ति, अतः कुत्रापि जलबन्धः नष्टः स्यात्। भवान् कृषिक्षेत्रं गत्वा तत् निवारयतु इति वदति। शिष्यः कृषिक्षेत्रं गच्छति, सर्वत्र पश्यति, एकत्र जलबन्धः नष्टः अस्ति। शिष्यः चिन्तयति, यत्र जलबन्धः नष्टः अस्ति तत्र मृत्तिकां स्थापयति, किन्तु जलप्रवाहः अधिकः अस्ति इति कारणतः तत् न तिष्ठति, बहु जलं तत्र गच्छति। अतः शिष्यः चिन्तयति, किं करोमि? एवं करोमि इति चिन्तयति। स्वस्य शरीरमेव तत्र स्थापयति, स्वशिरः स्थापयति, जलबन्धं सम्यक् करोति। एवं जलबन्धं सम्यक् कर्तुं स्वशरीरं स्थापयित्वा तत्र जलबन्धस्य समीकरणं करोति। किञ्चित् समयानन्तरं शिष्यः न आगतः। गुरुः चिन्तयति, शिष्यः कुत्र गतः? न आगतः इति चिन्तयित्वा कृषिक्षेत्रं गच्छति, तत्र पश्यति। शिष्यः जलबन्धे स्वशरीरं स्थापयित्वा शयनं कृतवान् अस्ति। गुरुः तं पश्यति। गुरोः शिष्यं दृष्ट्वा अतीव आनन्दः भवति। सः अतीव सन्तुष्टः, तस्मै ज्ञानं ददाति। सन्तोषेण तम् आलिङ्गति च। एवं स्वशरीरेण जलबन्धं समीकृत्य गुरोः वचनस्य परिपालनं कृतवान्, कर्तव्यं सम्यक् रीत्या समापितवान्। सः एव शिष्यः अस्ति आरुणिः इति। तस्य उद्दालकः इति अपरं नामधेयम् अस्ति। अहो, शिष्यस्य कर्तव्यपरता। कथायाः अर्थः ज्ञातः किल? धन्यवादः। नमो नमः।